श्रीविष्णोः षोडशनामस्तोत्रम्। औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभम् च विवाहे च प्रजापतिम् युद्धे चक्रधरम् देवम् प्रवासे च त्रिविक्रमम् नारायणम् तनुत्यागे श्रीधरम् प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलशायिनम् जलमध्ये वराहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते।